नमस्कार दोस्तों, आज हम करेंगे केतु के उपाय के लिए बीज मंत्र 108 बार करेंगे। इसे करने के लिए आप मेरे साथ साथ भी बोल सकते हैं या सिर्फ इसे सुन भी सकते हैं। ओम स्त्रां स्त्रीं स्त्रों सैं केतवे नमः। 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 ओम स्त्रां स्त्रीं स्त्रों सैं केतवे नमः।